पुरुषः अभिप्रीयते। आदित्यमण्डलान्तरवर्ती पुरुषः भवति अन्तः तद्धर्मोपदेशात्। तस्य एवं विधः धर्मः श्रुतिषु वेदान्तवाक्येभ्यः ज्ञायते, अतः एव तद्धर्मोपदेशात्। तो इदानीं केवलम् अन्तः इति पदम् एतावता मीमांसितम्। आदित्यपुरुषप्रतिपादनानन्तरं हि य एषोऽन्तरक्षिणिपुरुषो दृश्यता इत्यादिना प्रतिपाद्यस्य अक्षिपुरुषस्य ये च एतदस्मादर्वाञ्चो लोकाः तेषां चेष्टे मनुष्यकामानां च इति विभज्य आदित्यमण्डल अधस्तनमनुष्यादिलोककामेश्वरत्वं श्रूयते। तो आदित्यमण्डलान्तरवर्ती पुरुषं मनुद्य तस्य यश्चसौ आदित्य यश्चसौ यश्च पुरुषे एवं पुरुषस्य दक्षिणे यः पुरुषः उपलभ्यते उभयोः अभेदं प्रतिपाद्यते। तद्धर्मोपदेशात् य एषो अन्तरक्षिणे पुरुषो दृश्यता इत्यादिना प्रतिपाद्यस्य अक्षिपुरुषस्य ये च एतद् अस्मात् अर्वाञ्चो लोकाः अस्मात् आदित्यमण्डलात् यद्वा सूर्यलोकात् यद्वा सूर्यमण्डलान्तरवर्ती हिरण्यगर्भलोकं लोकम् अपेक्ष्य ये अर्वाञ्चो लोकाः तेषां चेष्टे मनुष्यकामानां च इति विभज्य आदित्यमण्डलाधस्तन मनुष्यादिलोककामेश्वरत्वं श्रूयते। तद् कथं तेन वाक्येन आदित्यपुरुषस्य सर्वैश्वर्यं सिद्ध्येत। न खलु राजकीययोः अनयोः अयं दुर्गाधिपतिः अयं तत्सीमाधिपतिरिति विभज्य कथने कस्यचित् दुर्गाधिपत्यवचनेन तस्यैव तत्सीमाधिपत्यम् अपि सिद्ध्यति। न खलु राजकीययोः यथा पुरा उदाहरणे दूषणम् इदानीम् उदाहरणं दूष्यते। यथा राजकीययोः अनयोः अयं दुर्गाधिपतिः अयं तत्सीमाधिपति इति विभज्य कथने कस्यचित् दुर्गाधिपत्यवचनेन तस्यैव तत्सीमाधिपत्यम् अपि न सिद्ध्यति। पुरा उदाहरणं भवता दत्तं संकुचित ऐश्वर्यः भवति मनुष्यादि ऐश्वर्युतामै मनुष्यादि कामेश्वरत्वं लोककामेश्वरत्वं मनुष्यादिलोकानां कामेश्वरत्वं तु तत्र तत् अस्मिन् भवता यदुदाहरणं दत्तं स एव दुर्गाधिपतिरेव केवलं दुर्गमात्रस्य अधिपतिर्न भवति किन्तु सीमाधिपत्यम् अपि तस्य भङ्ग्या भवति एव। एवं यदि एकः दुर्गाधिपतिः अपरः सीमाधिपतिः इति द्वयोः विशिष्य यदि संबोधनं क्रियते चेत् तु तत्र एवं तु न उच्यते यः दुर्गाधिपतिः स एव सीमाधिपतिरपि भवति। उभयोः पृथक् विभज्य कथने कस्यचित् दुर्गाधिपत्यवचनेन तस्यैव तत्सीमाधिपत्यम् अपि न सिद्ध्यति। ननु तथापि सर्वपापराहित्यं श्रूयते एव। तस्योदिति नाम स एव सर्वेभ्यः पाप्मभ्यः उदिता इति उदयति प्राणः प्रजानाम् उदयत्येष सूर्यः। तो उदय इति इत्यनेन किं सूच्यते उत उपरि गमनम्। एवं उदयः भवति अत्र गत्यर्थकधातुः वर्तते इण धातुः अन्य काचित् धातुः उदयः रामस्लाइजी न सम्प्राप्त गतौ धातु वर्तते स्वयं आयगतौ आयगतौ जी उदयः उपरि गमनम्। जी जी तो अत्र उपनिषत् अत्र अस्य नैरुक्तिको अर्थः एवं दत्तम् पाप्मा तस्योदिति नाम स एष सर्वेभ्यः पाप्मभ्यः उदिता। तथापि सर्वपापराहित्यं श्रूयते एव न च सर्वपापराहित्यं देवेषु संभवति। न वै देवान् पापं गच्छति पुण्यमेवामून् गच्छति इति श्रुतेः। देवानां
देवतानां तद् मनुष्यादिवत् पापपुण्यव्यवस्था देवानां न भवति। तो उदयः नाम उदयः भवति जीवविषयकम् एव। परिच्छिन्नैश्वर्यवतां सङ्कुचितैश्वर्यवत्वान् जीव एव इहाभिप्रेतम् इति ये पूर्वपक्षः। तो यदि न च पाप सर्वपापराहित्यं देवेषु न संभवति, देवेषु पाप्मना स्पर्शः एव न भवति, यतो हि देवानां पापराहित्यं स्यात्। अश्वयलोमान् विधूय अस्मात् लोकात् राहो चंद्र इव राहो मुखात् प्रमुक्तः सर्वान् पापान् विधूय अस्मात् लोकात् प्रैति। तत्र उदयः नाम पाप्मना उपरि गच्छन् उपरि गमनम्। तो तत् देवतानां विषये न भवति। न वै देवान् पापं गच्छति पुण्यमेवामुन् गच्छति इति श्रुतेः। यदि देवेषु अपि अनादि भव संचितानि प्रसुप्तानि पापानि सन्त्येव, तेषां देवत्वदशायां तेषु फल अनारम्भकत्वमात्रं नः वै देवान् इति श्रुत्यर्थम् उच्येत। तदा सर्वपापोदयवाक्यस्यापि स एव अर्थो अस्तु इति वाच्यम्। तो देवता भावं यावत् देवत्वं तावत् वरं तेषां पाप्मना स्पर्शादिकं न स्यात्। यावत् ते देवभावं प्राप्ताः तावत् देवभावा पुण्य पुण्ये यदानीं तेषां पुण्यात् पुण्यक्षयेण यदानीं ते अवर्त्वं प्राप्नुवन्ति, तो तदानीं तेषां पाप्मना स्पर्शः तस्माच्च पाप्मना उदयः सम्भवत्येव। तदा सर्वपापोदयवाक्यस्यापि स एव अर्थो अस्तु इति न वाच्यं न वक्तव्यं। यतो मोक्षशास्त्रे पापमशब्दः पुण्यस्यापि ग्राहकः। तत्र पापशब्दः मोक्षशास्त्रे पुण्यपर्यायः अपि भवति। यदि अस्मदादिभिः श्रीचक्रार्चनं क्रियते तत्र पुण्यं योऽमि स्वाहा पापं योऽमि स्वा उभयोः किं नाम उभयोः एव बन्धनहेतुत्वात् उभयोरेव पाप्मा। यथा स्वप्न इति जागृतावस्थायाः अपि तत्र अन्यथा गृह्णतः स्वप्नः निद्रा तत्त्वमजानता। तो जागृतावस्थायाः अपि स्वप्न इति पदेन उल्लेखः, स्वप्नावस्थायाः तु स्वप्नपदेन उल्लेखः अस्ति एव, जागृतावस्थायाः अपि स्वप्नपदेन उल्लेखः वर्तते। एवं पाप्मना विधूय यथा मत्वा धीरः हर्षशोकौ जहाति तदैव पाप्मना ब्रह्मविद्यापातकानि पुण्यानि च विनाशयति। अपुण्यपुण्यो परमे यम पुनर्भव निर्भरा शान्ता संन्यासिनो याति। तत्र मोक्षशास्त्रेषु पापम् अपि पुण्यम् कथं बन्धहेतुत्वात्। यदा सतोगुणस्यापि बन्धहेतुत्वं सुखसंगेन बध्नाति और ज्ञानसंगेन जानग। सतोगुणस्यापि बन्धहेतुत्वात् त्रिगुणानाम् एव तावत् बन्धहेतुत्वम् उक्तम्। एवं मोक्षशास्त्रेषु अपि पापानि पुण्यमेवामुनि गच्छन्ति श्रुत्यर्थं नः वै देवान् पापं गच्छेत इति श्रुत्यर्थम् उच्येत। तत्र पुण्यस्यापि ग्राहकः मुमुक्षं प्रति तस्यापि अनिष्टफलत्वात्। न सुकृतं न दुष्कृतम् इत्युपक्रम्य सर्वे पाप्मनो अतो निवर्तन्त इत्युभयत्रापि तत्प्रयोगाश्च पुण्यपापोदय राहित्यादिकं तु देवेषु अपि न संभवति इति चेत् न। तो एवं यथा लोके श्रूयते यद् दिव्यभावम् आशिसादिषोः कस्यचित् साधकस्य यथा तत्र पुण्यात् तस्य पुण्यम् अपि वियति पापम् अपि वियति। उभयोः अपुण्यपुण्यो परमे पुण्यानामपि उपरमः पाप्मनामपि उपरमः। तदनन्तरं स तु एवमेव देवानामपि स्यात् चेत् और देवतानामपि अनया रीत्या पाप्मना स्पर्शः न भवति इति चेत् न सुकृतं न दुष्कृतम् इत्युपक्रम्य सर्वे पाप्मानो अतो निवर्तन्त इति उभयत्रापि तत्प्रयोगश्च पुण्यपापोदयराहित्यादिकं तु देवेषु अपि न संभवति इति चेत्
न तत्र पुण्यपाप उभयोः राहित्यं देवतादिषु अपि न सम्भवति इति चेत् तन्न देवता विशुद्धसत्त्वप्रधानत्वात् देवेषु एव पुण्यम् एव श्रुतिवाक्यमपि पुरा उदाहृतमेव पुण्यस्यापि तत्र पुण्यमेवा अमो न गच्छति पुण्यमेवामो न गच्छति इति वाक्यशेषः वर्तते मंत्रस्य उत्तरार्धः। अत एव देवेषु एवं भवति इति न वक्तव्यं। पापमशब्दस्य अनिष्टफलत्वेन रूपेण क्वचित् अजहज्लक्षणया पुण्यसाधारण्येऽपि पापमात्रे गृहीतशक्तिकस्य तस्य मोक्षशास्त्रेऽपि तत्साधारण्य नियमाभावात्। यथा पापशब्दं पापनाम अनिष्टहेतुत्वं तत्र मोक्षदृष्ट्या मोक्षदृष्ट्या पुण्यस्यापि बन्धहेतुत्वात् मोक्षे बाधकत्वात् प्रतीपत्वात् पापसदृशम् एव पुण्यम् अपि पुण्यसाधारण्येऽपि पापमात्रे गृहीतशक्तिकस्य तस्य मोक्षशास्त्रेऽपि तत्साधारण्य नियमाभावात्। अन्यथा नेतं सेतुमहोरात्रे तरतो न जरा न मृत्युर्न शोको न सुकृतं न दुष्कृतं सर्वे पाप्मानोतो निवर्तन्त इति प्रकृतेषु अहोरात्र जरा मृत्यु शोक सुकृत दुष्कृतेषु अविशेषेण पापमशब्दस्य प्रयुक्त तात्पर्यानि अत्रापि तावत् साधारण्य प्रसंगात्। यदि एवं स्यात् यदि पापमात्रे गृहीतशक्तिकस्य मोक्षशास्त्रेऽपि तत् साधारण्यनियमः नास्ति। यदि साधारण्यनियमः स्यात् चेत् नैतं सेतुमहोरात्रे तरतो न जरा न मृत्युर्न शोको न दुष्कृतं न सुकृतं सर्वे पाप्मानो ततो निवर्तन्त इति प्रकृतेषु अहोरात्र जरा मृत्यु शोक सुकृत दुष्कृतेषु अविशेषेण पाप्म शब्दस्य इति अर्थमे सर्वे पाप्मानो अतो निवर्तन्त अस्मिन् वाक्ये जरा मृत्यु शोक सुकृतं दुष्कृतं सर्वेषाम् अपि पाप्मा इति एव अविधाकृतम् यदि प्रकृतेषु अच्छा तत् साधारण शब्दात् न चेष्टापत्तिः। तस्मिन्नेव प्रकरणे एष आत्मा अपहत पाप विजयो मृत्युर्विशोक इति सति अपि पापम शब्दे जरा मृत्युशोकानां पृथक् ग्रहणात्। अस्तु वा मोक्षशास्त्रे सर्वत्र पापम शब्दः पुण्यसाधारणः तथापि यत्र नासंगति। मोक्षशास्त्रेषु एवं स्यात् य एषोऽन्तरादित्ये पुरुषः हिरण्यमयः अत्र तु भवति उपासनाशास्त्रम्। उपासनायां पाप्मा पृथक् भवति पुण्यं पृथक् भवति उभयोः फलम् अपि उभयोः फलदृष्ट्यापि उभयोः पार्थक्यं भवति। एवं तस्मिन्नेव न चेष्टा अस्मिन्नेव। अस्तु वा मोक्षशास्त्रे सर्वत्र पापम शब्दः पुण्यसाधारणः तथापि अत्र न असंगतिः। कल्पान्ते मुक्तिं प्राप्स्यताम् कल्पान्ते मुक्तिं प्राप्स्यताम् हिरण्यगर्भाधीनां ब्रह्म साक्षात्कारवत्वेन तन्निर्धूत सकल पुण्य पाप पंजराणां प्रारब्ध मात्रानुवृत्तिमताम् पुण्य पापाल्पत्व अभिप्रायेण सर्व पापोदितत्व व्यपदेशार्हत्वात्। तो कल्पान्ते येषां हिरण्यगर्भादीनां मोक्षः भविता मोक्षः भवति भविष्यति ते हिरण्यगर्भादयः ब्रह्म साक्षात्कारवत्वेन तन्निर्धूत सकल पुण्य पाप पंजराणाम् ते संचुकोपान्तकाले परामृता परिमुच्यन्ते सर्वे। संचुकोपान्तकालः केषाञ्चित् मते भवति प्रलयकालः। तो तस्मिन् काले हिरण्यगर्भः अपि ब्रह्म साक्षात्कारवत्वेन तन्निर्धूत सकल पुण्य पाप पंजराणां प्रारब्धमात्र अनुवृत्तिमता। ये केवलं प्रारब्ध आरब्धं पुष्यति वपुः यद्वा
प्रेरितः संस्कारवा तेन चेष्टते शुष्कपर्णवत् इत्यादिवत् जीवन्मुक्तानां पापमना पुण्येन च स्पर्शः न भवति। पुण्यपाप अल्पत्वाभिप्रायेण तु तत्र सर्वथा पाप पुण्यपापयोः यत्र पापपुण्ययोः पुण्यपापयोः पापपुण्ययोः अल्पाचतरम् अच् पापे अच् न्यूना सन्ति। पुण्यपापयोः अल्पत्वविपेक्षया एवं प्रोक्तं यत् पुण्यपापे पाप तत्र पुण्य पाप्मशब्दः पुण्यसाधारणः अत्र अल्पत्वाभिप्रायेण एवम् उक्तम्। पापोदित सर्वपापोदितत्वव्यपदेशार्हत्वात् पुण्यस्यपि अल्पत्वे पापस्यपि अल्पत्वे वयोः अपि पापतुल्यत्वात् पापसदृशः एव बन्धहेतुत्वात् तत्र सर्वपापोदितत्वव्यपदेशः वस्तुतस्तु तद्व्यपदेशः परमेश्वरे एव न संगच्छति। तो तस्य न तु परमेश्वरे लोकानां देवानां केवलं पुण्यम अमून गच्छति पुण्यमेव अमून गच्छति। तद्देवता विषये तो तत्र देवता इति उक्ते सत्वे कस्यचित् देवतायाः सूर्यमण्डलान्तरवर्ती पुरुषत्वं निरस्तम्। इदानीं तत्र परमेश्वरस्यैव प्रयुक्त पाप्मशब्दस्य प्रयुक्ततया अन्यत्रापि तावत् साधारण्य प्रसंगात्। अस्तु वा मोक्षशास्त्रे पाप्मशब्दः पुण्यसाधारणः तथापि यत्र न असंगतिः कल्पान्ते मुक्तिं प्राप्स्यतां हिरण्यगर्भादीनामपि तन्निदधूत सकल पुण्यपापपञ्जराणां प्रारब्धम् अनुवर्तिमतां पुण्यपाप अल्पत्व इति विपीक्षया पुण्यस्यपि पापं यदा तत्र किं प्रोक्तं भाष्यकारेण भगवता प्रोक्तं परमात्मज्ञानं विना देवाप्यसुराः। तो देवाप्यसुरा नाम परमात्मज्ञानम् अज्ञानसामान्यात् देवाप्यसुरा नाम देवानाम् असुराणां च अज्ञाने कश्चित् भेदः नास्ति विशेषः नास्ति। देवापि अज्ञानिनः असुरापि अज्ञानिनः अदैव देवापि असुरा परमात्मज्ञानं विना देवाप्यसुरः। कथं सर्वपापोदितत्वं तत् पाप्मनः स्व आच्छादकाद उद्गमनं प्राकूत तदाच्छादितस्य घटति मेघमण्डलात् उदितत्वमिव प्राङ्ग मेघमण्डलाच्छादितस्य चन्द्रस्य। तो वस्तुतः तदेवोपदेशः परमेश्वरे न संगच्छति। सर्वपापोदितत्वं पाप्मनः स्वच्छाद अत्र कश्चित् पाठभेदः वर्तते। स्वच्छोदकात् उद्गमनं प्राप्त स्व आच्छादकात् येन मेघेन स्व आच्छादकात् मेघात् उद्गमनं चन्द्रमसः उद्गमनं तत्र पूर्वं तदाच्छादितस्य घटति मेघमण्डलात् उदितत्वमिव मेघमण्डलाच्छादितस्य चन्द्रस्य न कदाचित् अपि परमेश्वरः पापाच्छादित इष्यते। तद्वदपि अत्र परमेश्वरेऽपि पापपुण्याल्पत्व इत्यादि विधौ अपि परमेश्वरे कदानीमपि पाप्मनां पुण्यस्य वा स्पर्शः न संभवति। तत् यथा तत्र उदाहरणं दत्तम् उदाहरणेन अत्र विसङ्गतिः साधिता। विसङ्गतिः उदाहरणे यथा पुरा मेघेन आच्छन्नः चन्द्रः तदनन्तरं मेघापाये यथा स चन्द्रः तेन प्रमुच्यते एवमेव पाप्मना पुरा आच्छादितः पाप्मना अपगतेषु
पाप्मसु ततः प्रमुक्तः इति उच्यते तद्वत् परमेश्वरे न संभवति यतो हि न कदाचित् अपि परमेश्वरः पापाच्छादितः इष्यते। तत्र साधारणजीवः तदनन्तरं देवतादिवत् तत्सर्वं व्यावृत्य अतः प्राक् पापाच्छादनपिहितत्वस्वभावेषु ब्रह्मसाक्षात्कारनिर्धूत सकलतदाच्छादनेषु हिरण्यगर्भादिषु एव तस्यापि स्वारस्यं प्रतिपत्यामहे। तो पापमना आच्छादन पिहित स्वभावेषु पुरा पापमना इदावणकम् अपि वर्तते। महापापवतां देवी ज्ञानवार्ता न रोचते यतो हि तेषाम् अज्ञानवार्ता रोचते। ज्ञानवार्तायां पाप्मना ते पूर्वम् आच्छन्नाः पिहितस्वभावः। ईदृश ब्रह्मसाक्षात्कार निर्धूत तत् सकलाच्छादनेषु इदानीं ब्रह्मसाक्षात्कारः आत्मनः नित्यशुद्धबुद्धिमुक्तस्वभावं जानन्ति प्रत्यभिजानन्ति तदानीं तेषां तदाच्छादनं निरस्तं तस्मात् पाप्मना ते निर्धूताः। तदानीं हिरण्यगर्भादिषु एव तस्यापि स्वारस्यं प्रतिपत्यामहे। तो एवं जीवस्य हिरण्यगर्भादिषु इव तस्यापि स्वारस्यं प्रतिपद्यामहे। ननु आदित्यपुरुषस्य उदितिः नाम विधान तन्निर्वचन वचन तद्वेदन फलकथनानन्तरं तस्यर्घ नाम च गेष्णौ तस्मादुद्गीतस्तस्मात् त्वे एव उद्गाता एतस्य हि गाता इति ऋक्सामयोः तद्गानरूपत्वं तस्मादेव हेतुः उद्गीतभक्तिरुद्गीतसंज्ञावत्वं तद्गायकस्य ऋत्विज उद्गात्र परमेश्वरः इति पूर्वपक्षन्यायः। तत्र पूर्वपक्षेण अत्र शङ्का क्रियते। आदित्यपुरुषस्य उदितिः तत्र उदितिः नाम पाप्मना उदिति पाप्मना उद्गमनम् उदिति। तो परमेश्वरः आदित्यपुरुषस्य उदितिर्नाम विधानतः तन्निर्वचन तद्वेदन फल कथनानन्तरं तस्य ऋक्षराम च गेष्णौ तस्मात् उद्गीत तस्मात् त्वेव उद्गाता एतस्य हि गाता इति। अत्र ऋक् च साम च गेष्णौ उभौ गीतिना साम इति लिखितं। ऋषद्युडः साम गीयते। तो ऋक् च साम च गेष्णौ तस्माद् उद्गीतः तस्मात् तु एव उद्गाता। यः गायनं करोति उद्गायनं तस्य नाम उद्गाता। तस्मात् तु एव उद्गाता एतस्य हि गाता। अनेन वचनेन ऋक्सामयोः तद्गानरूपत्वं तस्मादेव हेतोः उद्गीतभक्तेः उद्गीतसंज्ञावत्वं तद्गायकस्य ऋत्विज उद्गात्रि परमेश्वरः इति पूर्वपक्षन्यायः। तत्र उद्गीतभक्तेः उद्गीतसंज्ञावत्वं तद्गायस्य उद्गीतं गायति इति उद्गीताः तस्य नाम ऋत्विज उद्गात्रि परमेश्वरः। यः ऋत्विक् यश्च उद्गाता स परमेश्वर एव भवति इति पूर्वपक्षन्यायः। सिद्धान्ते तु ऋत्विज उद्गात्र परमेश्वरः इति पूर्वपक्षन्यायः। सिद्धान्ततस्तु परमेश्वर एव। अत्र पूर्वपक्षन्यायः एतावता सूर्यमण्डलान्तर्वर्ती पुरुषस्य जीवत्वं कश्चित् देवः देवता वा इति पूर्वपक्षः। सिद्धान्ते परमेश्वर एव। कुतः तद्धर्माणाम् उपदेशात् स एष सर्वेषां लोकानाम् ईष्टे सर्वेषां कामानां तस्योदितिर्नाम स एष सर्वेभ्यः पाप्म उदितः इत्यादिना प्रतिपादिताः सर्वलोककामेश्वरत्व सर्वपापराहित्यादयो धर्मा हि पारमेश्वराः। एवं अत्र येषां तु विवेचनं जातं ये सर्वेभ्यः पाप्मभ्यः उदितः भङ्ग्या पुण्यात् अपि उदितः इत्यादिना
प्रतिपादिताः सर्वलोककामेश्वरत्व सर्वपापराहित्यादयो धर्मा हि पारमेश्वरा एको हि रुद्रो न द्वितीयाय तस्थुः य इमान् लोकान् ईशत ईशनीभिः एको बहूनां यो विदधाति कामान् इत्यादि श्रवणात् सर्वाधारस्य इदानीं सूत्रस्य अपरार्थः प्रथमस्तु अन्तः इति पदं व्याख्यातम् तन्त्रान्ते कः वर्तते तत्र जीवः वा ईश्वरः वा कश्चित् देवताविशेषः वा तत्सर्वं तस्य विचारं तस्य विवेचनां विधाय इदानीं सिद्धान्तं प्रतिपादयति सिद्धान्ते तु परमेश्वर एव कथं तद्धर्मोपदेशः प्रतिपादिताः सर्वलोककामेश्वर कामेश्वरत्व सर्वपापराहित्यादयो हि धर्मा पारमेश्वराः एको हि रुद्रो न द्वितीयाय दसु एको बहूनां यो विदधाति कामान् इत्यादि श्रवणात् सर्वाधारस्य सर्वगतस्य आदित्यान्तरवर्तित्वं न संभवति इति यदुक्तं तत्र न विरोधः सर्वाधारः सर्वगतः परमेश्वरः साधकानुग्रहाय हिरण्मयं किमपि रूपं समास्थाय सवितृमण्डलम् अधिवसति एको नैकतः किं तत्सत्यं अस्य दक्षिणीयानाम् आदित्यमण्डलब्राह्मणे एवमेव तत्र आदित्यमण्डलान्तर्वर्ती पुरुषः परब्रह्म एव इति येषां पाठे सूच्यते योऽयं दक्षिणयक्षणपुरुषः तस्य भूरिति शिरः अच्छ इति जातम् इत्यादि श्रवणात् सिद्धान्तः साधकानुग्रहाय हिरण्मयं किमपि रूपं समस्थाय सवित्रमण्डलम् अधिवसति तदवत्त्वं तत् सोमेन्द्रादिदेवता विषयः स्तोत्रीय ऋगसामगेयत्वं सर्वात्मनि ब्रह्मणि उपपद्यते न तु अन्यत्र इति चेत् न गेषणौ ऋग् सामगीतिना सामवेदस्य सामवेदः गीतिना गायनं गीयते सामवेदस्य ऋषज्जूडः सामगीयते तो तत्र ऋग्वेदे ऋत्विज गायकस्य ऋत्विज उद्गात्रिपरमेश्वरः ये पूर्वपक्षः इति पूर्वपक्षन्यायः सिद्धान्ते सर्वेषां परमेश्वर एव तो तद्धर्मोपदेशादिति बहुवचनान्त समासेन धर्मबाहुल्यं विवक्षितम् इत्यत्र तद्धर्माणाम् इति बहुवचन सादृश्यं बहुवचनान्त समासः त एष इति ननु छान्दोग्यश्रुतिः इह उदाहरिता तत्र स एष सर्वेषां लोकानाम् ईष्टे सर्वेषां कामानाम् इति सर्वलोक कामैश्वर्यां न श्रूयते किन्तु ये च एतस्मात् पराञ्चो लोकाः तेषां चेष्टे देवकामानां च इति कतिपय लोककामैश्वर्यं श्रूयते तत् ऐश्वर्यं यद् भवति तत् सकललोक ऐश्वर्यं न श्रूयते कश्चित् लोकविशेषाणां वा ऐश्वर्यम् अत्र श्रूयते तत्तु परिचिन्न ऐश्वर्याधिकारिक देवता विशेषलिंगम परमेश्वर साध्यम विरत्समेव तो यदि ईश्वरवत् केषाञ्चित् यद्भवति तस्याज्ञा पारमेश्वरी यति आगमेषु तंत्रशास्त्रे प्रसिद्धम् किन्तु तत्र पारमेश्वरी आज्ञा तत्र सादृश्येनैव भवति ईषदूनत्वं तत्र भवति तस्याज्ञा पारमेश्वरी परमेश्वरः तस्य द्वारेण जनान् ज्ञापयति इति तत्र नास्ति स एष सर्वेषां लोकानाम् इष्टे अर्थात् सर्वलोकानां लोक काम ऐश्वर्यं न श्रूयते किन्तु ये च अस्मात् पराञ्चो लोकाः तेषां चेष्टे देवकामानां च इति कतिपय लोककामैश्वर्यं श्रूयते तत्तु परिचिन्न ऐश्वर्याधिकारिक देवता विशेषलिंगम् आधिकारिक देवतानां यत्र भवति आधिकारिकाधिकरणे मैत्रावरणाभ्यां तदस्य अस्य द्वितीयं जन्म तत्र उत्पत्तिः तत्र यदैश्वर्यं भवति आधिकारिकानाम् ऐश्वर्यं तस्मिन् किञ्चित् न्यूनता भवति किञ्चित् परिचिन्न ऐश्वर्यं भवति
देवता विशेष लिंगानां लिंगस्य अतएव इदं लिंगम पूर्वपक्ष साधकत्वेन उदाहृतं शंकर भाष्ये। पूर्वपक्ष साधकत्वेन उदाहरितं लिंगम परिच्छिन्न ऐश्वर्याधिकारिक देवता विशेष लिंगम परमेश्वर साध्यम विरुद्धमेव अतएव इदं लिंगम पूर्वपक्ष साधकत्वेन उदाहरितं शांकर भाष्ये सत्यम अक्ष्यादि पुरुषयोर ऐक्यम सिद्धम कृत्वा ततः सिद्धस्य सर्वलोक कामेश्वरत्वस्य अनुवाद रूपमिदं भाष्यम न तो श्रुति वाक्योदाहरण रूपम। तो भाष्ये यत् इदं लिंगं पूर्वपक्ष साधकत्वेन उदाहरितं शंकर भाष्ये तत् आदित्यमण्डलस्थ पुरुषयोः आदित्यमण्डलस्य मण्डलस्थ पुरुषस्य और पुरुषस्य उभयोः ऐक्यमपेक्षया एवं साधित तस्य साधनाय एवं उदाहरितम्। ऐक्यं साधितं तत्र अनया युक्त्या ऐक्यं प्रतिपादितम्। ऐक्ये हि तयोर्विभज्य उक्तम् आदित्यमण्डलोपरितनलोक कामेश्वरम् अधस्तनलोक कामेश्वरत्वं च एकधर्मिकं भवति सर्वलोक कामेश्वरत्वं पर्यवस्यति। तो तत्र अन्यत्र अपि लिखितं यैषोऽन्तरादित्ये पुरुषः तत्र आदित्यमण्डलान्तरवति किं तस्य भूशिरः भुवः बाहु स्वपादौ तत्र भूलोकपरिमितं यद्वा भूलोक मात्रस्य कामैश्वर्यं तत्र नास्ति तद् समस्त लोक कामैश्वर्यं भवति। तो तत्र उभयोः ऐक्येन उभयोः अपि समस्त लोक कामैश्वर्यं स्वतः एव सिद्ध्यति। चैकधर्मित्वं भवत् सर्वलोक कामेश्वरत्वं पर्यवस्यति विभज्य ऐश्वर्यकथनं परमुपासनार्थम् इति सिद्ध्यति। ये विभज्य तत्र लोकानाम् ऐश्वर्यम् अत्र विभज्य लोक ऐश्वर्यकथनं परम उपासनार्थम् इति सिद्ध्यति। ननु अक्षादित्य पुरुषयोर ऐक्य सिद्धिरेव कुतः अस्य ऐक्य सिद्धि यत्र ननु नाम ये अत्र प्रत्यवस्थिताः ते वेद प्रामाण्यं न स्वीकुर्वन्ति कुतः वेदवाक्येन इत्येवस्य अर्थः अस्य प्रत्युत्तरं स्यात्। यतोहि य एषोक्षिणी पुरुषः ये किं वर्तते देव ईशावास्य शुक्लयजुर्वेदीयानाम् ईशा एक चत्वारिंशत्तमे अध्याये देवेंद्र मिश्रा जी आज्ञा स्वामी बाबा श्री चरण प्रणम्यन्ते जी ईशावाक्यमिदं नहीं ये अस्मिन् वक्त ये यमसूर्य प्राजपूषन्नेकर्षे यमसूर्य प्राजापत्य व्यूहरश्मिन् समूहते जो यत्ते रूपं कल्याणतमं तत्ते पश्यामि यो असौ पुरुषः यो सौ आदित्ये पुरुषः सोऽहमस्मि। किं वर्तते सम्पूर्णं मंत्रस्य उत्तरार्धः सम्यक् न स्फुरति। पूषन्नेकर्षे यम सूर्य प्राजापत्य व्यूहरश्मिन् समूहते जो यत्ते रूपं कल्याणतमं तत्ते पश्यामि योऽसावसौ आदित्ये पुरुषः सोऽहमस्मि। योऽसौ आदित्ये इति पदं तत्र नास्ति। योऽसौ पुरुषः योऽसौ पुरुषः सोऽहमस्मि। पुरुषः नाम आदित्यमण्डलान्तरवर्ती पुरुष इति तु अकथनेनैव वा योऽसौ आदित्ये पुरुषः सोऽहमस्मि तद्धर्मोपदेशात् स अच्छा। तो यादित्ये तिष्ठन् आदित्यादन्तरो यश्चक्षुः तिष्ठः चक्षुषोऽवन्तर इत्यादि श्रुतिषु परमेश्वरस्य च अक्षादित्ययोर ऐक्यावसायात्। तत्र आदित्य उभयोः ऐक्यं कथम् इति वादिना आशङ्क्यते। तो तत्र आदित्य पुरुषयोर ऐक्यसिद्धिरेव कुतः अक्षी आदित्य पुरुषयोर ऐक्यसिद्धिरेव कुतः उच्यते यदयं हिरण्मयः पुरुषो मण्डलाधिष्ठाता हिरण्यगर्भरूपः यदि वा परमेश्वरः
उभयथापि आदित्यमण्डलस्थ एव अयं पक्षिस्थोऽपि तत् यद्यत् तत् सत्यमसौ स आदित्यो य एतस्मिन् मण्डले पुरुषो यश्चायं दक्षिणे अक्षन् पुरुषः आदित्यश्चक्षुर्भूत्वा अक्षिणि प्राविश इत्यादि श्रुतिषु हिरण्यगर्भादिरूपस्य मण्डलाधिष्ठातुः अधिष्ठातुः य आदित्ये तिष्ठन्नादिस्यादन्तरो यश्चक्षुषि तिष्ठश्चक्षुरो अन्तरः इत्यादि श्रुतिषु परमेश्वरस्य च अक्षादित्ययोर ऐक्यावसायात्। तो एवं श्रुतीनाम् उदाहरणं दत्त्वा श्रुतितात्पर्यं तत्र उद्दिश्य उभयोरैक्यं श्रुतिवाक्येन ज्ञायते। अस्माचार्यैस्तु सर्वव्यापको परमेश्वरः पुरुषस्य दक्षिणे अक्षिणे सर्वाधिकम् उपलभ्यते। तदैव यः आदित्यान्तर्वर्ती आदित्यमण्डलान्तर्वर्ती पुरुषः स सर्वव्यापकः सन्नपि पुरुषस्य दक्षिणे क्षिणि अधिकतमम् उपलभ्यते। अतैव दक्षिणे क्षिणि नोचेत् पुरुषः पुरु इति तु शब्दगत्या एव तस्य सर्वव्यापकत्वं सिद्ध्यते। इह च नामरूपैक्यादि ऐक्येन अधिदैवतमन्तरादित्ये अध्यात्ममन्तरक्षिणी च मण्डलाभिमानी पुरुषस्य परमेश्वरस्य च उभयत्रापि एकस्यैव उपासना विधान प्रतीतेश्च। तो एक यस्मिन् य आदित्ये तिष्ठन्नादित्यादन्तरो यश्चक्षुषि तिष्ठन् चक्षुषो अन्तर् इत्यादि श्रुतिषु अपरा एका श्रुतिः यत्र उदाह्रियते पूर्वपक्षेण परमेश्वरस्य च अक्षादित्ययोर ऐक्यावसायात्। इह च अस्मिन् प्रसंगे नामरूपैक्येन अधिदैवतमन्तरादित्ये अध्यात्ममन्तरक्षिणे च मण्डलाभिमानी पुरुषस्य परमेश्वरस्य च उभयत्र अपि एकस्यैव उपासना विधान प्रतीतेश्च। तत्र उपासना विधेत् आदित्यमण्डलान्तरवर्ती पुरुषस्य और दक्षिणक्षिणे अक्षन् पुरुषस्य उभयोः पृथक् पृथक् उपासनाया विधानं नास्ति, एकस्यैव वर्तते उपासनाया विधानम्। अस्य मण्डलब्राह्मणे बहुविस्तीर्णं विवेचनं वर्तते। देवेन्द्र मिश्रमहाभाग आज्ञा स्वामिपादाः। यदि कदाचित् तद्दिनम् अस्माभिः अधीतम् अस्माभिः उपाकर्मे श्रावणी प्रयोगे अस्य अध्ययनं कृतम् अस्माभिः। कदाचित् अवसरः मिले चेत् तस्य महता अस्य विस्तरः अपि वर्तते। अस्य उपरि भाष्यं वर्तते राजहंसानन्द सरस्वती स्वामिनाम्। आज्ञा स्वामिपादाः। अस्य उपरि भाष्यं वर्तते। यदि कदाचित् तस्य क्वचित् लभ्ये चेत् आज्ञा तस्य साहाय्येन अस्य निगूढोऽभिप्रायः अस्माभिः अनुसन्धीयते। आज्ञा त्वम्। न चादित्यपुरुषस्य नामरूपादि उपदेशानन्तरं यैषो अन्तरक्षिणिपुरुषो दृश्यते इत्युपक्रम्य तस्य एतस्य तदैव रूपं यदमुष्य रूपं यावौ अमुष्य गेषणौ तौ गेषणौ तन्नाम इति आदित्यपुरुषनामादीनाम् अक्षिपुरुषे अतिदेशात् तयोर्भेदः प्रतीयते, अर्थात् न प्रतीयते। अभेदे अतिदेश अनपेक्षणात् इति न शङ्कनीयम्। तत्र यद् पुरा उदाहरणं दत्तमासीत् सामजगेषणौ तस्मादुद्गीतस्तस्मात् तस्मात् तु एव उदगाता एतस्य हि गाता। साम्नः स्थानविशेषविशिष्टवाचित्व शङ्कया रूपस्य ऐच्छिकस्य प्रतिष्ठानभेदशङ्कया च अतिदेशोपपत्तेः। दृश्यते हि तद्यत् तत् सत्यमसौ स आदित्य इति उपक्रान्तस्य हिरण्यगर्भस्य मण्डले अक्षिणि च विशेषविशिष्टवाचित्वेन भिन्ने अहरहमिति नामनी दृश्येते तद्वद्रूपस्यापि स्थानभेदेन भेदशङ्कया एव य एतस्मिन् मण्डले पुरुषस्तस्य भूरिति शिरः भुव इति बाहु स्व इति पादौ इत्यादिना क्वचिदुपदिष्टस्य योऽयं दक्षिणक्षणपुरुषः तस्य भूरिति शिरः इत्यादिना अन्यत्र अपि उपदेशः।
एवं च मंडलाभिमानिनः तदंतरयामिनश्च अक्ष आदित्ययोः अनुगतत्वम्। तो अनुगतत्वम् अपि अभेदैव तावत् भवति। इह तयोः अन्यतरस्य अक्षिण्यादित्ये च एकस्यैव प्रतिपाद्यं च अन्तर्याम्यधिकरणसत्य सति पर्यालोचनालभ्यं समानमेव पूर्वपक्षसिद्धान्तयोः। अंतर्याम्यधिकरण सति अविद्याधिकरण पर्यालोचनेन अलभ्यम यद समानमेव पूर्व पक्ष और सिद्धांते तत् सामान्यमेव। किंतु सिद्धांते किं वैशिष्ट्यम शरीर श्रवणात् सत्य विद्यायामेव अत्रापि मंडलाभिमानी आधिकारिक पुरुषः प्रतिपाद्यो न तो परमेश्वरः इति पूर्वपक्षिणो विवादः। तो आधिकारिक पुरुषः एकस्तु वसिष्ठः उत्पन्न हिरण्यगर्भस्य मानसः पुत्र वसिष्ठः। क्यों जी बॉबी? द्वितीयः मित्रावरुणाभ्यां तदस्य द्वितीयोत्पत्तिः। मित्रावरुणाभ्याम् अपरः एकः वसिष्ठः उत्पन्नः। तो यह द्वितीयः वसिष्ठः तस्य नाम भवति आधिकारिकः। स कश्चित् कर्मविशेषं सम्पादयितुम् एव तस्य उत्पत्ति इत्यादिकं भवति। तत् कश्चित् कर्मविशेषस्य कर्मविशेषं साधयितुं तस्य उत्पत्तिः पूज्यते। तो एवमेव यः परमेश्वरः सर्वव्यापकः स एव कश्चित् कृत्यविशेषं सम्पादयितुं आदित्यमण्डलान्तर्वर्ती हिरण्मयः पुरुषः इति पर्यवसितः। ये पूर्वपक्षः। पूर्वपक्षिणो विवादः अत्र इदम् उच्यते स्थानविशेषेण एकस्य उपासनार्थं विभज्य प्रतिपाद्यमानम् ऊर्ध्वाधरलोककामेश्वरत्वं सर्वलोककामेश्वरत्वरूपं पर्यवस्यति। तत्तु परमेश्वर एव संरक्षति। तो अन्यत्र अस्मात् किम् आहृतम् अस्माभिः किं तत्र याचितमण्डनन्यायेन यः दक्षिणे पुरुषः तस्य भूरेव शिरः भुवः बाहुः स्वः पादौ। तो अधस्तनी केवलं भूलोक परिमितम यदि केवलम एक संकुचित कामेश्वर्यं स्यात् चेत् तो तर्हि तु तस्य जीवत्वं यद्वा अवरत्वम् आधिकारिकत्वम् इति समीचीनम्। किन्तु तत्र सर्वलोकैश्वर्यत्वं सर्वलोककामैश्वर्यत्वं भवति। तत् केवलं परमेश्वर एव संगच्छति इति उक्ता इति तत्र तत्तु परमेश्वर एव संगच्छत इति एवं अर्थतः फलितलिंगम् अभिप्रेत्य एव शाङ्करभाष्येऽपि सिद्धान्ते लोककामेशित्रित्वम् अपि निरङ्कुशं श्रूयमाणं परमेश्वरं गमयति इति उक्तम्। तस्माद् इह न काचित् अनुपपत्तिः सर्वेभ्यः पाप्मभ्यः उदितः। इदानीम् उदितः अत्र अस्य वाक्यस्य मुख्यार्थः अस्य वाक्यस्य मुख्यार्थः को वर्तते पाप्मभ्यः उदयति। अस्य वाक्यस्य मुख्यार्थः सर्वस्मात् पापाद् उद्गमनरूपो देवेष्वपि न संभवति। न हि कश्चित् जीवो नीरे स्थितः तस्मात् शकुन्त एव पापपञ्जरे स्थिते तस्मात् पापाद् तस्माद् अपादानात् ऊर्ध्वं गच्छति। तस्माद् यथा कुतश्चिद् अपादानात् तं विहाय उद्गतः सर्वात्मना तत्सम्बन्धरहितो भवति। एवं वयं सर्वात्मना पापसम्बन्धरहिता इति अयमर्थो लक्षणया प्रतिपाद्यते। इदानीं पाप्मना उदेति सर्वपाप्मभ्यः उदिति सर्वेभ्यः पाप्मभ्यः उदितः इत्यस्य पदस्य अत्र व्याख्या भवति। पूर्वपक्ष उत्तरपक्ष सिद्धान्तैः एभ्यः अनेन पदेन किं स्वीक्रियते किं न स्वीक्रियते अस्य विचारः श्वः विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने
ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभास नारायण। टीवी का बवाल है, टीवी बनवाओ नहीं। फेंक दो टीवी अब। कितना पैसा लगाएंगे, कितने बार बनवाते थे इसको। इसका पैसा क्या लगेगा खर्चा, और नया क्या मिलेगा, ये दोनों का टारगेट हो तो पता चलेगा। कौन जी है गंगा सागर का, मना कर रहे थे, वही नहीं ले रहे हो कोई। खाने में ऐसा होगा, जाते समय हम लोगों को लोअर बर्थ कोटा में यहाँ से मिलेगा, आते समय नहीं मिलेगा, तो हम लोग किसी दूसरी ट्रेन में बनाएंगे, आएंगे खुर्दा, और खुर्दा से उतर करके जो दूसरी ट्रेनें आती है बैठ लेंगे, सवेरे आ जाएंगे। जाओ या तो न जाओ, तबीयत तबीयत भी ठीक रहे न रहे, मजा में तेरे। हाँ, रहने दीजिए, अब फिर मेरा शायर भी है। पैर ठीक हो जाएगा, पैर ऐसा रहे थोड़े रहेगा हमेशा। इतना चोट लग गई, घाव हो गई, बस खा भी दिन दवाई देखा। काहे इतना देर लगाओ, देखा मतलब खुले वो
ये भैया लेके आ ना गए का ओ देर लगाओ तो लड़की कर मतलब खोल लेवे बाय या तू खोलत ना हो इधर हो अब हम जाए यार से वो आवे यार से ही ना तो जाता है वो जी फोन कर तो होई